धूर्वयं वयं धूर्वामः देवानां शिवनितमं शशितमं प्रपितमं जुषतमं देवभूतमं वनस्पतिर्सोदभूतो गन्धाढ्यो गन्धोत्तमम् आघ्रेयं सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपम् आघ्रापयामि दीपं दर्शयामि ॐ चन्द्रमा मनसो जातचक्षुः सूर्यौ अजायत श्रोताद्वायुष प्राणश मुखादग्निरजायत इदग्वङ्घभिः प्रजननं मे असुदसवीराग्वं सर्वगणाग्वं स्वसे आत्मशनि प्रियाशनि पशुशनि लोकसन्न्यभयशनिः अग्निः प्रजां बहुलां मे करोत वन्नं पयोरेतो यशमासु धत्ते साज्यं च वर्ज संयुक्तं बन्धिनः योजितं मया दीपं गृहाण देवेश त्रैलोक्यशिविरापहं भक्त्या दीपं प्रवक्ष्यामि देवत्वं परमात्मने त्राहि मां निर्याद्घोरात् दीपज्योतिर्नमोऽस्तु ते।